नमः श्रीगुरुभ्यो नम ओ श्रीकृष्णपरब्रह्मणे नम श्रीमद्भगवदीता अथ उवाच एवम् सततयुक्त ताये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः श्री भगवानुवाच मैया वेश्य मनो ये माम् नित्य युक्त ता वपासते श्रद्धया परयोपेता तेमे युक्ततमा मता ए पक्षरम अनिर्देश्यम अव्यक्तं परयुपासते सर्वत्र गमचिन्त्यम च कूटस्थम् अचलं ध्रुवं सन्नियं इन्द्रियग्रामम् सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मां ये सर्वभूतहिते रताः क्लेशोदिकतरस्तेषाम् अव्यक्तासक् चेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्यस्य मत्पराः अनन्ये नैव योगेन मां ध्यायन्तपासते तेषाम् अहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्था मय्या वेसितचेतसां मय्येव मन आधत्स्वा मयि बुद्धिं निवेशया निवसिष्यसि मयि वा अथ ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामि प्राप्तुम अभ्यासेप्य असमर्दोसी मतकर्म परमो भव मदर्धमपि कर्माणि पूर्वं सिद्धिमाप्स्यसि अथैततप्य सेक्टरसी मद्योगमाश्रितः सर्वकर्मफलत्यागम् ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानम् विशिष्यते ध्यानात् कर्मफलत्यागः त्यागाच्चान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहंकारः समधुकसुखः क्षमी योगी यतात्मा दृढनिश्चयः मयि अर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः अनपेक्षुचिर्दक्षः उदासीनो गतव्यधः सर्वारम्भ परित्यागी यो मद्भक्तः समे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः समे प्रियः समः शत्रौ च मित्रे च तथा मानापमानयो शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिः भक्तिमान्मे प्रियो नरः एतु धर्म्याम रोतामिधम् यतोतम पर्युपासते श्रद्धाधाना मत परमा भक्तास्ते तीवमे प्रिया हा ओम तत्सत इति श्री महाभारते शतसाहस्र्याम संहितायाम वैयासिक्याम भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे भ